नाम मंत्र विज्ञानम श्री महाभारते विष्णु सहस्रनाम स्तोत्राध्यायः सानुबद्धः। पाठारंभ मंगलम्। श्री विष्णु सहस्रनाम स्तोत्रम् पंचायुध स्तोत्रम् द्वादश नाम पंजरम् पाठ समापन मंगलम्। महालक्ष्म्याः अष्टोत्तरशतनाम स्तोत्रञ्च। विषयसूची। उपोद्घातः तत्र सप्तविषयाः। नवप्रकाशन कारणं प्रकाशनीयं मुद्रण प्रकार विशेषः पठन योग्यता संप्रदायः अनुबन्धाः कृतज्ञता। द्वितीयो विषयः सहस्रनाम प्राशस्त्यं। तृतीयो विषयः श्रीभाष्यकार गुरुपरंपरा। चतुर्थः पाठारंभ मंगलम्। पंचमः सहस्रनाम स्तोत्राध्यायः। तत्र दश विषयाः उपविषयाः। सहस्रनाम भूमिका, षट्प्रश्नी, षडुत्तरी, ब्रह्मलक्षणं, मंत्रपाठ परिकरः, ध्यानं, ध्यानान्तरं, विष्णु सहस्रनाम स्तोत्रं मूलं, श्लोक विशेषः, फलश्रुतिः। अनन्तरं षष्ठो विषयः अनुबन्धः। सप्तमः पंचायुध स्तोत्रम्। अष्टमः द्वादश नाम पंजरम्। नवमः पाठ समापन मंगलम्। दशमः लक्ष्म्यष्टोत्तरशतनाम स्तोत्रम्। एकादशः विष्णु सहस्रनामावलिः। द्वादशः लक्ष्मी अष्टोत्तरशतनामावलिः। त्रयोदशः अनुबन्धः। प्रथमः सहस्रनाम तत्त्वम्। अनुबन्धः द्वितीयः भाष्य निर्वचन वार्तिकसारः। पंचदशः अनुबन्धः। तृतीयः सज्जन अभिनन्दनम्। अत्र अनुबंध विषय सूचिका। शुक्लांबरधरं विष्णोर्नाम सहस्रस्य श्री महाविष्णोः प्रीत्यर्थे कैंकर्य रूपे विश्वाधारं गगनसदृशं योगी हृद्यानगम्यं त्रिककुटे धाम महाद्रिधृत विश्वसृके इष्टो विशिष्टः मार्धिरुद्धः हविः हरिः विरतः मार्गः प्रणमः निवृत्तात्मा सदक्षरम् असत्क्षरम् परायणः अशोकः शौरिः शूरः स्तुतः सत्परायणः त्रिलोकधृत वाजसनिः पर्जन्यः पावनः आनन्दहुतभुग्भोक्ता नैकदः अद्भुतः कपिरव्ययः जीवनः प्राणधृत कीर्तनीयस्य प्रजाः याति प्राधान्यं नैवो उपजायते युज्येतात्मा सचंद्रार्कनक्षत्रं प्रथमं परिकल्पितः आचारप्रभवो धर्मः योगज्ञानं शिल्पानि कर्म च जगतः प्रभवाप्ययं सहस्रनामतस्तुल्यं शाश्वते
सहस्रकोटी यत्र योगेश्वरः ध्रुवानीतिर्मतिर्मम सुखिनो भवन्ति सर्वत्रम् अच्छिद्रम् आपदामपहर्तारम् वेदाच्छास्त्रं परं नास्ति नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं श्रीनारद उवाच भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः पंकजशंख मुख्यनिधिभिः युक्तां सदा लक्ष्मभिः लक्ष्मीप्रसीद गन्धमाल्यशुभ्रे त्रिभुवनतापहरे कामां क्षीरोदसंभवां मंगलां देवीं वनदुर्गां ब्रह्मविष्णुशिवात्मिकाम् इति श्री पांचरात्रे अनुबन्धः अत्र सहस्रनामतत्त्वे मंत्रसिद्धान्तमार्गः प्रधानार्थविनिर्णयः ब्रह्मलक्षणनिर्देशः प्रतिपादनफक्किका शतक आद्य अंत्यनामानि प्रधानार्थ उपबृंहणम् उक्तार्थसंग्रहः पंचसिद्धान्तनिर्णयः सांख्यं च योगजं तत्त्वं षड्गुण्यागमसंभवम् अत्र उपोद्घातः नवप्रकाशन कारणम् भगवन्नामसहस्रं हि पाठान्तरसहस्रैः अद्य प्रकीर्णप्रायं दृश्यते। संघशः संकीर्तन अवसरेषु अपपाठाः सोढुम् अशक्याः भवन्ति। महर्षिपरम्परा प्राप्तानां आचार्य उपदिष्टानाम् अर्थानाञ्च विस्मारकाः भवन्ति। अतः समीचीनपाठ प्रचारार्थ एव अयमस्माकं प्रयत्नः। प्रकाशनीयम् अत्र महाविष्णोः पंचसिद्धान्तनिष्ठानिर्णयं भट्टपराशर भाष्यं वरदार्य निर्वचन भाष्यं वार्तिकञ्च अनुसृत्य पाठप्रतिष्ठा सम्पादिता। एवं आचार्यैः अनुसन्धीयमानाः अनुबन्धश्लोकादयोऽपि तथैव स्थापिताः। तथा महालक्ष्म्याः अष्टोत्तरशतनामस्तोत्रस्य पुराणान्तर्गतं पार्वतीश्वरसंवादरूपं पाठम् अपहाय पांचरात्र अंतर्गतः भृगुसनत्कुमारसंवादरूपः पाठ एव सांप्रदायिकः विष्णुसहस्रनाम संवादरूपः विष्णुसहस्रनाम अनुगुणः प्रकाशितः। मुद्रणप्रकाश विशेषः किंच संहिता संधिनियम संभवानि एव नाम्नां रूपाणि पृथक् पृथक् अत्र निवेशितानि। यथा विष्णुर् वषट्कारो इत्यादि। क्वचित् कंसरेखान्तः संधिरहितानि रूपाणि पदपाठज्ञानार्थं निवेशितानि। यथा भूतकृत प्लस भावो इत्यादि। प्रायः विसर्गसन्धिरेव अत्र प्राचुर्येण दृश्यते। विसर्गस्य च विकाराः अष्टौ ओ श ष स ऋ जिह्वामूलीयः उपध्मानीयः लोपः इति। जिह्वामूलीयस्य ह इत्येव चिह्नम्। उपध्मानीयस्य
ऊर्ध्वमुख अर्धबिन्दुः अधोमुख अर्धबिन्दुश्च एवं चिह्नं लोपप्रसंगे च कंसरेखायां विसर्गः एव स्थाप्यते। अनेकपदघटितस्य मध्ये छेदशङ्कारहस्य च नाम्नः एकत्वज्ञानार्थम् उपरि अवधिचिह्नं स्थापितं। यथा प्रथमम् अवधिचिह्नम् अनन्तरं मुक्तानां परमागतिः इति अनन्तरम् अवधिचिह्नसमापनम्। एवं शत्रुजित् शत्रुतापनः इत्यादि मूलबाह्याश्लोकाः बाहुरेखान्तः स्थापिताः। बाहुरेखायाः आङ्ग्लभाषायां ब्रैकेट इति नामधेयम्। एवं पाठज्ञानसौकर्याय अयं विषयः प्रथमम् अवश्यम् अवेक्षणीयः। पठनयोग्यता मंत्रकल्प अनुसारिणां त्रैवर्णिकानां मंत्रविशेषरूपेण सहस्रनामाध्याये यथा अधिकारः तथा स्तोत्रविशेषरूपेण सर्वेषां जीवानाम् अस्ति अधिकारः इति सर्वेषां पूर्वाचार्याणाम् अभिप्रायः। सर्वेषामेव भावशुद्धिः अधिकारप्रापिका न क्रियाकारकादिपरिपाटी। गरीयसोऽपि भगवत्प्रसाद एव फलहेतुः। लघीयसि किं दण्डवारितः इति भट्टपादाः आहुः। तथापि आचार्यमुखेन उपदेशं प्राप्यैव अस्य पाठादिकं कर्तव्यं न अन्यथा। गुरुभक्तिः अत्यन्तम् आवश्यकी। वैष्णवदीक्षा च इत्येवमर्थजातं शङ्करभगवत्पादाः अपि आहुः। सम्प्रदायः सहस्रनाम्ना शाब्दः क्रमविशेषः महाभारतमुखेन व्यासरूपिणा नारायणेन उपदिष्टः। आर्थः तत्त्वविशेषस्तु स्वयं विश्वक्सेनादिभ्यः पाञ्चरात्रसिद्धान्तमुखेन उपदिष्टः। विश्वक्सेनेन परम्परया भगवद्रामानुजमुनेः अनुग्रहेण भट्टपराशरगुरुः भगवद्गुणदर्पणं भाष्यम् उपकृत्य शब्दार्थ उभयसम्प्रदायम् अपि अरक्षत्। एवमसौ साम्प्रदायिकाः पन्थाः अनुबन्धाः। सहस्रनाम अध्यायादयस्तु भारतादिषु यावत् पठिताः तेषां पूर्वापर अनुबन्धतया शौनकादिभिः पूर्वाचार्यैश्च सर्वशाखा प्रत्ययन्यायं शेषपूर्ण उपब्रह्मणादिन्यायं च अनुसृत्य श्लोकान्तराणि प्रकरणान्तराणि च अनुसंहितानि। तत्र तान्यपि तथैव स्थापितानि मया। पाठशोधनार्थम् अनुसृतानि प्रमाणानि प्रथमद्वितीय अनुबन्धयोः दर्शितानि। एवम् अत्र पंचसिद्धान्तनिष्ठा निर्णयः ज्ञातो भवति। किंच नामावली मंत्ररूपेण नाम्नां प्रयोगोपि विज्ञातो भवति। व्यासपराशरादि संप्रदायश्च सुरक्षितो भवति। सहस्रनाम प्राशस्त्यं महाभारत सारत्वात् ऋषिभिः परिगानतः वेदाचार्य समाहारात् भीष्मोत्कृष्टमतत्वतः परिग्रहातिशयतः गीताद्यैकार्थ्यतश्च नः सहस्रनाम्नामध्यायः
उपादेयतमो मतः इति भट्टपराशरस्य ज्ञेयं गीतानामसहस्रं ध्येयं श्रीपतिरूपमजस्रम् इति शङ्करभगवत्पादस्य श्रीभाष्यकार गुरुपरंपरा अस्मद्गुरुभ्यो नमः। ओम अस्मत्परमगुरुभ्यो नमः। ओम अस्मत्सर्वगुरुभ्यो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीपराशरभट्टार्यः श्रीरङ्गेशपुरोहितः श्रीवत्साङ्गसुतः श्रीमान् श्रेयसे मेस्तु भूयसे। वन्दे गोविन्दतातौ मुनिमथमनवै लक्ष्मणार्यं महाद्दं ध्यायेयं यामुनार्यं मम हृदि तनवै राममेवाभियायां पद्माक्षं प्रेक्षिषीया प्रथममपि मुनिं नाथमीडे शठारिं स्तौमि प्रेक्षेय लक्ष्मीं शरणमशरणः श्रीधरं संश्रयेयम्। ओं नमो गजवक्त्राद्यैः पारिषद्यैः प्रशासते श्रीरङ्गराजसेनान्ये सूत्रवत्यासमेयुषे। नमो नारायणायेदं कृष्णद्वैपायनात्मने यदामुष्यायणा वेदाः महाभारतपञ्चमाः। भट्टपराशर भाष्य अनुसारी श्री विष्णु सहस्रनाम स्तोत्रम् अनुबंध सहितं संपादकः तिरुनारायणपुरम् अरैयर श्रीरामशर्मा उभयन्याय वेदान्तालंकारः। प्रकाशकः डॉक्टर चक्रवर्ती मळूरु रामय्यंगार्यः। श्री कोकं वा आकुमार श्रीशैलाचार्य स्मारकं प्रकाशनम्। मुदलयांडान स्वामी सन्निधि मेलुकोटे मंड्य जिल्ला कर्नाटक राज्यम्। अनुबंधः भाष्य निर्वचन वार्तिक सारः। भाष्य निर्वचन वार्तिक ग्रंथः विस्तरशः महान् अस्ति। श्री उ वे महामहिमोपाध्यायः कांची प्रतिवारि भयंकरम् अण्णङ्गराचार्यः संग्रहेण इदं श्रोतुम् इच्छति स्म। तस्मै अहं सारसंग्रहं कृत्वा विज्ञापितवान्। तेन एकं पत्रम् आशीर्वादरूपेण
मह्यं लिखितं तत्पत्रं पठामि। श्रीमते रामानुजाय नमः। प्रतिवादिभयंकरार्य गुरवे नमः। श्रीमतो यदुशैलविद्वदभिजातस्य भाष्यनिर्वचनवार्तिकसारम् अनुभूय बोभवीति महानन्दसन्दोहः यदभाणि भवता पञ्चमुनिसमादृतः पञ्चसिद्धान्तनिष्ठानिर्णयः इति पठितं स्तुत्वैव तत् स्मारं स्मारं गद्गदगलद्बाष्पानन्दतुन्दिलैः अस्माभिः वेदोक्ताः आशिषः भवति प्रयुज्यन्ते प्र आ इति। संकेतः भा भट्टपराशर भाष्यं नि निर्वचन भाष्यं वा वार्तिकम्। नमस्त्रिगुण निर्व्यूढ़ प्रकृत्यंगाय जिष्णवे जगदुज्जीवन स्फार ज्ञानानंदाय विष्णवे शुक्लांबरधरम्। वार्तिकम् एवमादि षट् श्लोकी इयं द्वयमन्त्रसारः। विष्णोर्नाम्नां सहस्रस्य। वार्तिकम् अयं बहुदेशकोश अनुसारी पाठः। ऋषिर्नाम्नाम् इत्यादि पाठस्तु उद्दिष्ट शब्दाभावादि दोष संवलितः। विश्वाधारम्। वार्तिकम् योगिभिः हृदये जीवस्य तदाधारत्वेन भगवदाकारस्य च ध्येयत्वात् विश्वशब्दः सर्व अवयव रुधिर प्रसारणद्वारा अवयवान् विशत् हृदयं प्रकाशद्वारा शरीरा अवयवान् विशन्तं जीवात्मानं च अभिधत्ते। ध्यानस्य अंगुष्ठादावपि दर्शनात् तद्वारणायैव विश्वशब्द निर्देशः। एतेन विश्वाकारम् इति पाठान्तरं न आदृतम् इत्येव। योगिहृद्ध्यानगम्यम्। वार्तिकम् हृच्छब्देन अत्र हृदा मनीषा मनसाभिकक्तो ये एनं विदुरमृतास्ते भवन्ति इति भक्तिविशेषः उपनिषदुद्घुष्टः प्रदर्शितः। एतेन योगिभिर्ध्यानगम्यम् इति केवलध्यानपरः पाठः न आदृतः इत्येव। त्रिककुटे धाम द्विषष्टितमः त्रिषष्टितमश्च नाममन्त्रः अयम्। अत्र भाष्यं प्रथमवाक्यं त्रिककुद्धामा त्रिपाद्विभूतिलक्षणं परमं धाम यस्य सः। द्वितीयं वाक्यं त्रिककुप् धामेति केचित् उभयथापि अवयवाः लक्ष्यन्ते। तृतीयं भाष्यम् अथवा त्रिककुप् शब्दः ज्ञानादिषट्कयुगल त्रिकलक्षकः। धाम धर्मी पूर्णषाड्गुण्यविग्रहः इत्यर्थः। चतुर्थं वाक्यं यद्वा आहर्षं निरुक्तं त्रिककुटे तथैवासं त्रिककुदो वाराहं रूपमास्थितः तस्मात् त्रिककुदित्युक्तः। अस्मिन् पक्षे धामेति नामान्तरं ज्योतिरिति च अर्थः। अत्र निर्वचनभाष्यं व्याख्यातॄणामभिप्रायः नामैकत्वेऽपि कीर्तितः इति। वार्तिकम्
ಲಕ್ಷಣಯ ತ್ರಿಕಕುದ್ವ್ಯಾಖ್ಯಾನಂ ಅಸ್ವರಸಂಮಿತಿ ಯದ್ವಾ ಇತಿ ಪಕ್ಷಾಂತರಾರಂಭಸ್ಯ ಬೀಜಂ ವ್ಯಾಕರಣ ನಿರುಕ್ತ ಆರ್ಷ ನಿರ್ವಚನ ಪ್ರಸ್ಥಾನೇನ ನಾಮಾನಿ ನಿರುಚ್ಯಂತೆ ಇತಿ ಭಾಷ್ಯಾರಂಭೆ ಪ್ರತಿಜ್ಞಾನಾತ್ ನಿರ್ವಚನ ಪ್ರದರ್ಶನಾಚ್ಚ ನಾಮಭೇದ ಪಕ್ಷ ಏವ ಭಾಷ್ಯಕಾರಾಭಿಮತಃ ಮಹಾದ್ರಿಧೃತ್ 63 ನಾಮ ಭಾಷ್ಯಂ ಮಹಾಂತಂ ಮಂದರಂ ಮಥನೆ ಧೃತವಾನ್ ಅತ್ರ ವಾರ್ತಿಕಂ ಏತೇನ ಧೃಕ್ ಇತಿ ಪಾಠಃ ನ ಆದೃತಃ ಇತ್ಯೇವ ವಿಶ್ವಸೃಕ್ द्विचत्वारिंशदधिकशततमः नाम मंत्रः अत्र निर्वचन भाष्यं सृज विसर्गे ऋत्विगित्यादि सूत्रे सृजेः क्विनो विहिततया क्विन् प्रत्ययस्य कुः तत्र बहुव्रीह्याश्रयणात् क्विप्यपि कुः यथासंख्य परिभाषया जस्य गः पाक्षिकम् अवसानचर्त्वम् इति अत्र वार्तिकम् एतेन सृड् इति पक्षः दृग् इति पाठश्च नादृतः इत्येव इष्टो विशिष्टः 10,300 नाम भाष्यम् एवम् उदरेण भृतैः चतुर्मुखादिभिः मुख्यैरपि अविशेषेण जनयित्रीव वाञ्छितः इति इष्टः अविशिष्टः निर्वचन भाष्यम् एकं नाम वार्तिकम् एतेन नामभेदपक्षः नादृतः इत्येव महर्धिरुद्धः महर्धि इति एकं नाम रुद्धः इति एकं नाम अत्र उच्चारणे महर्धिरुद्धः इति वार्तिकं महर्धिः रुद्धः आर्षी संहिता इति वृद्धाः एतेन रुद्धः इति लौकिकः पाठः प्रत्युक्तः इर्रुद्धः इति लिपि प्रकारस्थो न शास्त्रीयः यथा देवतास्तु 33 व्यज्यन्ते व्यञ्जनैरपि अंशैः तास्तानि जीवन्ति चन्द्रैः चान्द्रैः षोडशभिस्वरैः देवानाम् अवमो अग्निः स्यात् तस्य रेफो हि वर्णकः वक्र इत्यत्र रेफस्य अवमस्य अधः स्थितिः लिपौ प्राधान्येऽपि अर्क इत्यत्र निकर्षात् अर्धतो ऊर्ध्वता स्वतस्वरेण संयोगे स्वरूपेण स्थितिर्मता अमृतं प्राश्नुवानस्य न स्वरूपच्युतिः क्वचित् दिक्पालदेवेषु असुरः नैरृतः अपि यत्र लक्ष्यताम् इति हविः हरिः नामद्वयं भाष्ये समयं ज्ञात्वा तेभ्यः भक्तेभ्यः दीयते तैः आदीयते च इति हविः तद्विघ्नम् अपहरतीति हरिः द्वितीयं वाक्यं हविर्हरिरिति एकं नाम इडो बहुदङ्गेषु हरे भागं कृतुष्वहं वर्णस्य मे हरिश्रेष्ठः तस्माद्धरिरहं स्मृतः इति अत्र वार्तिकं भाष्ये अथवा इत्यादि शब्दाभावात् अनारभ्याधीतमिदं
वाक्यं न स्वाभिमतपरं किन्तु नामैक्यपक्षस्य प्रदर्शनार्थं स्यात्। किंच वर्णस्य मे हरिः इति उत्तरार्धे केवल हरित्वस्यैव विवृतत्वात् पूर्वार्धेऽपि चकार समुचितार्थे तदेव ग्राह्यं न तु हविर्हरिरिति एकं नाम इति अस्य तात्पर्यम्। परत्र 650 नाम्नि हरिनाम्न्यपि एतन्निरुक्तश्लोकस्यैव निदर्शनात् एकत्र हरणात् अन्यत्र हरिद्वर्णात् हरिः इति च न पौनरुक्त्यम्। निरुक्तश्लोके उपहूतं भागम् इति तु हरणकर्मीभूत वस्तुप्रदर्शनार्थं न तु नामैक्यनिर्वाहार्थम्। तत्रैव निगमने तस्मात् हरिरहं स्मृतः इति केवलं हरित्वस्यैव स्थापनात्। अन्यथा तस्मादस्मि हविर्हरिः इत्येव निर्वचनमभविष्यत्। तथा च आदानप्रदान प्रतिसम्बन्धिभेदात् हविरिति नाम्नोऽपि न पौनरुक्त्यम्। विरतः मार्गः इति नामद्वयम्। भाष्यं निसर्गनैरपेक्षेण कृपणात् राज्यादेः विरतः भरद्वाजादिमुनिभिः मृग्यत इति मार्गः। द्वितीयं वाक्यं विरजो मार्ग इति पाठे निर्दोषः तद्दर्शितो मार्ग इति। अत्र वार्तिकं पाठान्तरव्याख्यानमिदं प्रदर्शनार्थं न तु स्वाभिमतम्। प्रणमः भाष्यं प्रणामयन्ति इति स्तौत्या निरुक्तस्य स्वगुणैः चराचर नामनात् प्रणमः। वार्तिकं प्रणव इति पाठान्तरदर्शनेऽपि तस्य च नाम्नः व्युत्पत्तेश्च उत्तरत्र दर्शयिष्यमाणत्वात् अन्यत्र तत्। सहस्रनाम भाष्य वार्तिकं पूर्वदिनात् पठितात् अग्रे पठ्यते। निवृत्तात्मा 55,400 नाम। तत्र भाष्यं तत्र निवृत्तिधर्माचार्यो नरनारायणादिः परमवैराग्यख्यापनाय विषयेभ्यः प्रत्याहृतमनाः इति। अत्र वार्तिकम् एतेन विमुक्तात्मा इति पाठः न आदृतः इत्येव। सदक्षरम् असत्क्षरम् इति नाम द्वयम्। भाष्यम् एवं नित्य निरुपाधिक सद्भाव साद्गुण्याभ्यां सत् अस्य च विशेषणम् अक्षरम्। अप्रशस्त पाप प्रसक्तेषु असत् क्षरञ्च। निर्वचन भाष्य यद्वा सविशेषणे इमे द्वे नामनी अक्षरं सत् क्षरम् असत् इति। वार्तिकम् अत्र भाष्ये पाठान्तर नामभेदादि प्रदर्शनाभावात् क्रमेणैव प्रतीकधारणाच्च तादृशं भेदादिकं न आदृतम् इत्येव। निर्वचनकर्तुः पाठान्तरं तु
सदसत्क्षरमक्षरम् इति गम्यते। अयम् एकदेशी पाठः न अतीव आदरणीयः। परायणः 92-500 नाम। भाष्यम् परमा भक्तिः अस्मात्। अत्र वार्तिकम्। भाष्ये बहुव्रीहेरेव समासस्य दर्शितत्वात् बहुव्रीहिपदानां विशेष्यलिङ्गत्वनियमात् पुल्लिङ्गपाठ एव युक्तः। विष्णोर्नाम सहस्रम् इत्यादि लिङ्गबलात् सहस्रमपि नाम्नां विष्णोरेव परमपुरुषस्य विशेषणम्। न तु पुल्लिङ्गमेव विष्णोः स्त्रीलिङ्गं देवतायाः क्लीबलिङ्गं ब्रह्मणो विशेषणम्। पंचसिद्धान्तनिष्ठा निर्णयश्च ब्रह्मणः परमपुरुषत्वमेव स्थापयतीति समवधेयम्। स्तुतः इति एकं नाम। भाष्यम् काले तत्तदभिलषितसिद्धये स्तुतः इति। वार्तिकम् एतेन स्तुतिः इति पाठः न आदृतः इत्येव। अशोकः इति एकं नाम। भाष्यम् एवं कस्यचित् अपि अनाथस्य अहानात् तद्विषये अशोकः विशोकः। अत्र वार्तिकम् कस्यचिदपि इति इत्याद्यवधारणात् शोक अत्यन्ताभाव एव गम्यते, न तु शोकध्वंसः इति अशोकपाठ एव भाष्यकारसम्मतः श्रेयान्। शौरिः शूरः इति नामद्वयम्। भाष्यम् उत्पलावदके देशे शौरिसंज्ञो अच्युतस्थितः धराधरे चित्रकूटे रामः शूरः इति। अत्र वार्तिकम् एतेन वीरशौरिः इति पाठः न आदृतः इत्येव अर्चावतार प्रकरणात्। सत्परायणः इति अष्टाधिकं 700 नाम। भाष्यम् पुल्लिङ्गत्वे सन्तः अस्य परायणम् इति यथा ज्ञानी तो आत्मैव मे मतम् इति। अत्र वार्तिकम् क्लीबपाठे भक्तैः प्राप्यः इत्यर्थस्य विवरणेऽपि तस्य नामान्तरेषु दर्शनात् सम्प्रदायरहस्यस्य ज्ञानिनाम आत्मत्वस्य कुत्रापि अनिरूपणात् पुल्लिङ्गपाठ एव युक्तः। त्रिलोकधृत् इति एकं नाम। भाष्यम् अशेषाणामपि
धारणपोषणयोः भरकत्वात् इति। अत्र निर्वचनभाष्यम् त्रीन् लोकान् धरतीति धृञि धारणे षष्ठी समासोऽयम्। धृक् इति पाठे धृष्णोतीति ये धृषा प्रागल्भ्ये लक्षणया वा तदर्थलाभः। अत्र वार्तिकम् धारणस्य अभिधेयत्वे उपलक्षणविधया पोषणादिलाभः ज्यायान् न तु लक्षणया इति इष्टः पन्थाः। वाजसनिः द्व्युत्तर अष्टशततमन्नाम। निर्वचनभाष्यम् वाजम् ऐहिकमन्नम् सनति संभजति सर्वधातुभ्य इति इन्। वार्तिकम् एतेन वाजसन इति पाठः न आदृतः इत्येव। पर्जन्यः पावनः इति नामद्वयम्। भाष्यम् तथा पवत इति पवनः पविः गत्यर्थः। वार्तिकम् अत्र भट्टोक्त्या अनुग्राहकस्वरूपप्रकरणात् पावन इति पाठ एव पंडितैः पठितः। भाष्य आदर्श कोश एकदेशे पवन इति पठितम्। अत्र पावनस्सर्वलोकानाम् इति पुरस्तात् भाष्योक्तम् अतिदेश्यम् अर्थानुसारात् नामसाम्यात् भाष्यकोशेषु बहुषु पावनः इत्येव पंडितैः पाठात् शांकरोऽपि निदर्शनम्। अनन्तहुतभुग्भोक्ता इति एकं नाम। भाष्यम् इंद्रः हुतभुक् प्रजापतिः भोक्ता तौ महान्तौ अस्य इति। निर्वचनभाष्यम् अनन्तौ अनवधिकमाहात्म्यतया महान्तौ। वार्तिकम् एतेन छेदः निरस्तः। अनन्तो हुतभुक् इति पाठश्च न आदृतः। नैकदः एकं नाम। भाष्यम् एकं ददतीति एकदाः तद्विरुद्धाः नैकदाः। असंख्येय ब्रह्मालंकारदायिन्यः अप्सरसः अस्य इति। वार्तिकम् एतेन नैकज इति पाठः न आदृतः इत्येव। अद्भुतः एकं नाम। भाष्यम् अपूर्ववत् अति विस्मयनीयः। वार्तिकम् विस्मयत्वेन अनिरूपणात् पुल्लिंगपाठ एव। संदिग्ध असंदिग्धयोः असंदिग्धे प्रतिपत्तिः इति न्यायः। क्लीबत्वे तु विस्मयो विस्मयनीयो वा इति संदेहात्। कपिरव्ययः एकं नाम। नवशततमम्। निर्वचनभाष्यम् अनश्वरः सुखं पाति
स उक्तः कपिरव्ययः। वार्तिकम् कपित्वस्य अस्य मुख्यत्वात् अव्ययः पूर्वतो भवेत्। एवं अव्ययाय कपये इति मंत्रपाठः सिद्धः। नामभेदश्च निरस्तः। अप्यय इति पाठश्च न आदृतः इत्येव। जीवनः एकं नाम। भाष्यम् ग्राहं गंधर्वत्वेन जीवयन्। वार्तिकम् कर्तरि ल्युप् प्रत्ययस्य शत्रा सूचनात् कर्तुश्चात्र पुंस्त्वनिर्णयात् पुंस्त्वमेव ज्यायः। जीवनम् इति पाठः न आदृतः। प्राणधृत् एकं नाम। भाष्यम् तान् मातृवत् धारयति च इति। वार्तिकम् एतेन प्राणभृत् इति पाठः नादृत इत्येव। प्राणभृत् शब्दश्च जीवात्मवाचकः। अतः प्राणधृत् इति पाठ एव परमात्मवाचकः श्रेयान्। कीर्तनीयस्य। भाष्यम् अद्य प्रभृति भगवान् कीर्तनारम्भम् अर्हति इत्युक्तम् कीर्तनीयस्य इति। वार्तिकम् एतेन कीर्तनम् यस्य इति पाठः प्रत्युक्तः। प्रजार्थी चाप्नुयात् प्रजाः। वार्तिकम् अनुक्रमेण प्रजाः इति बहुवचनमेव ज्यायः। याति प्राधान्यमेव च। वार्तिकम् अस्मत्साम्प्रदायिकः प्राचीन बहुकोश अनुसारी च अयमेव पाठः। पादचतुष्टयेऽपि चतुर्णां विधेयत्वानुसारेण क्रियावाचकपदानामपि चतुर्णां वृत्यौचित्यं च नैवोपजायते। वार्तिकम् निर्धारकत्व सामर्थ्य औचित्यादेव औचित्यात् एवकार एव ज्यायान्। युज्येतात्मा। भाष्यम् नियमवतो भक्तस्य आनुषंगिणीम् अभ्युदय सिद्धिमाह आत्मा चेतनः। वार्तिकम् एतेन आत्मसुखेति निःश्रेयसार्थकः पाठः प्रत्युक्तः। द्यौः सचन्द्रार्क नक्षत्रं खम्। वार्तिकम् खशब्दसमभिव्याहारात् द्युशब्दस्य स्वर्ग एव अर्थः। स्वस्य खस्यैव च चन्द्रार्कनक्षत्रवैशिष्ट्यम् इत्यर्थः। आचारः प्रथमं परिकल्पितः। भाष्यम् प्रथमप्रतिपाद्य धर्मः इति। वार्तिकम् प्रधानार्थ इत्यर्थः। एतेन कल्प्यत इति पाठः प्रत्युक्तः। कल्पते इति न आदृतश्च। आचार प्रभवो धर्मः। भाष्यम् आचारः शौचादिः तदङ्गः श्रौतो धर्मः इति। वार्तिकम् तदङ्ग इति बहुव्रीहिः। आचारस्य प्रभवो मूलकारणम् अङ्गानामङ्गी प्रधानयाग इव धर्मः। एतेन आगम आचार धर्म अच्युतानाम् अप्रच्युत एव मूलमूलिभावः
प्रदर्शितो भवति। आचारः प्रथमो धर्मः इति तु प्रथमपरिकल्पितत्वोक्त्या पिष्टपेषणन्यायं मूलमूलिभावभङ्गं च प्रसञ्जयति इति अलम्। योगज्ञानं भाष्यं योगस्य ज्ञानं वार्तिकं योगो ज्ञानम् इति पाठे तु ज्ञानपदम् अनालम्बनम् अनन्वयमेव अवलम्बते। शिल्पानि कर्म च भाष्यं धनुरायुर्गान्धर्वप्रभृतीनि दृष्टार्थानि उपविद्याः शिल्पानि सर्वत्र अनुष्ठेयं कर्म। वार्तिकम् एतेन शिल्पादीति कर्मविशेषणपाठः प्रत्युक्तः। जगतः प्रभावाप्ययम् वार्तिकम् अयं बहुदेशकोशानुसारी पाठः सहस्रनामाध्याय प्रतिपाद्य उपक्रमश्च यथा जगत्प्रभुं इति अनन्तम् इत्यनेन प्रथमं ततश्च यतस्सर्वाणि इत्यादिना चरमं च प्रतिपन्नः पाठः। तदुपसंहारश्चात्र तथा विश्वेश्वरम् अजम् इत्यनेन प्रथमं ततश्च प्रभवाप्ययमित्यनेन चरमं च पाठः प्रतिपन्नः। प्रभुमव्ययम् इति पाठस्तु विश्वेश्वरशब्देन पुनरुक्तदोषम् उपक्रमान्तब्रह्मलक्षण अनुपसंहारं च स्वकण्टकं घटयन् स्वयं विघटते। सहस्रनामतस्तुल्यम् वार्तिकम् तोलनस्य अवधिसापेक्षत्वात् पंचम्यर्थे तसिः युक्तः। तुल्यशब्दपर्यायः तत्तुल्यशब्दोऽयम् अत्र इति कश्चित् आह। स्पष्टास्पष्टयोः स्पष्टे प्रतिपत्तिः इति न्यायेन अत्र नामतस्तुल्यम् इत्येव ज्यायः। शाश्वते वार्तिकम् शाश्वान्निति शब्दमजानानः कश्चन शासते इति पाठं प्रक्षिपन्ने न तेन शास्यते। सहस्रकोटियुगधारिणे वार्तिकम् अपि माषं मषं कुर्यात् छन्दोभङ्गं न कारयेत् इति दिशा ईकारान्तः कोटिशब्दः बहुमन्तव्यः। भट्टपराशरार्यस्य यमकरत्नाकरे कोटिशब्दः सव्युत्पत्ति प्रतिपादितो द्रष्टव्यः। यत्र योगेश्वरः वार्तिकम् योगानाम् ईश्वरः इति रामानुजभाष्यम्। एतेन योगीश्वरपाठः प्रत्युक्तः। ध्रुवा नीतिर्मतिर्मम वार्तिकम् नीतिश्च ध्रुवाः निश्चलाः इति मतिर्मम इति रामानुजभाष्यम्। एतेन काश्मीरादिपाठाः न आदृताः इत्येव। सुखिनो भवन्ति वार्तिकम् भवन्तु इति अपपाठः। सर्वत्र मच्छिद्रम् सर्वं त्रायते इति सर्वत्रम् न छिद्रमस्मिन् किञ्चित् कदाचिदपि इति अच्छिद्रम्। एतेन सर्वत्र
निश्छिद्रम् इति पाठप्रक्षेपः परिहृतो भवति। आपदामपहर्तारम् वार्तिकम् इतः परम् मुक्तकश्लोकषट्कम् भगवतः प्राप्यत्वे सति प्रापकत्वम् निरूपयते मन्त्ररत्नम् षट्पदम् निरूपयति। एवञ्च स्तोत्रपाठ उपक्रमे शुक्लाम्बरधरम् इत्यादि श्लोकषट्केन यदुपक्षिप्तम् तत् उपसंहृतम् भवतीति सुघटितम् पाठप्रस्थानम्। वेदाच्छास्त्रम् परम् नास्ति। वार्तिकम् उद्देश्य विधेय प्रतियोग्यादीनां स्पष्टप्रतीतेः औपम्य व्यंजक अलंकारांतर सत्वप्रतीतेः वाक्यद्वये एकाकारत्व औचित्याच्च अयमेव पाठश्रेयान्। वेदशास्त्रादिति तु न तथा। वेदशास्त्रात् परम् किंचिन्नास्ति किम् इति प्रश्ने शास्त्रम् इत्येव खलु उत्तरयितव्यम् भवति। तथा च शेषपूर्णम् न्यायावतारः क्लेशे खलु तद्भङ्गाय न्यायस्य उपयोगः। वेदाच्छास्त्रम् इति अक्लेशेनैव अन्वयसम्भवात् नैव न्यायावतारप्रसङ्गः। परशब्दद्वयमपि प्रकर्षार्थकम् न तु अन्यार्थकम्। नारायणायेति समर्पयामि वार्तिकम् समर्पयेत्तत् इति भागवतपुराणे मौलः अस्य पाठः। प्रयोगसमये पूर्वाचार्यैः समर्पयामि इति पठितम्। अत्र श्रीमन्नारायणेति पठन्तः प्रक्षेपन्याय छन्दोभङ्ग मौलपाठ विरोधादिभिः असङ्गततमाः एव इति स्पष्टम्। यदक्षरपदभ्रष्टम् वार्तिकम् पारायणेषु दोषसम्भवः जिह्वाद्यनुल्लेखनादिभिः दृष्ट एव। भ्रमप्रमादादयोऽपि पुरुषदोषाः साधारणाः। यथा तत्कार्यम् सर्वगतस्थाणुः सिद्धिः अमृत्युक् धामः सत्यः सिद्धिसङ्कल्पः कामः प्रदः अमृतांशः नैकशृङ्गः सर्वसः शबर्दादिकः बद्धोन्मुच्येत अडलां श्रियमाप्नोति दैत्याश्यनि बाणवर्षी विष्णुर्बसत्कारो इत्तो वितित्तत्तित्ते तियन्ति नौसो उसः इष्टो विशिष्ट शिष्टेष्टः शिखण्डी नौषो वर्षः इत्यादयो हि अपपाठाः सत्पाठविरोधिनः। एते भूताः भवन्तः भविष्यन्तोऽपि निर्दाक्षिण्यम् आचार्यैः अनुशास्याः अनुशिष्टानामपि स्खलने दोषोद्धाराय सर्वपाठान्ते श्लोकोऽयम् पठ्यते यदक्षरपदभ्रष्टम् इति। कृतज्ञता
ಪರಶುಕಪುರಾಭಿಜಾತಃ ನಲ್ಲೂರುಪುರ ಪ್ರಸಿದ್ಧ ವೈದ್ಯವರಃ ಯದುಗಿರಿ ನಿವಾಸ ರಸಿಕಃ ಕೌಂಡಿನ್ಯಃ ಚಕ್ರವರ್ತಿ ವಂಶಾಖ್ಯಃ ವಾಧೂರಾರ್ಯಪದಾಬ್ಜ ಪ್ರಣೀತಭಾರಃ ಸದರ್ಥ ಗಂಭೀರಃ ಆರ್ಯೋ ರಾಮಸಮಾಖ್ಯಃ ಪ್ರಕಟೀಕೃತ ನಾಮ ನಿರ್ವಚನ ಸಾರಃ ಸಂತತ ಚಿಂತಿತ ನಾಮ ಪ್ರಕಾರ ಸತ್ಪಾಠ ದರ್ಶನೋತ್ಕಂಠಃ ಭಗವದ್ಭಾಗವತಾನಾಂ ಆಚಾರ್ಯಾಣಾಂಚ ಕಿಂಕರೋ ಅಕುಂಠಃ ನಿರ್ಮಿತ ನಾನಾ ಪುಣ್ಯಃ ಶ್ರವಣೀಯ ಗುಣಾಕರೇಷು ಯೋ ಗಣ್ಯಃ ಸಂಸ್ಕೃತಿ ರುಗ್ಣ ಶರಣ್ಯಃ ಹರಿರಿವ ಸೌಹಾರ್ದಮಾತ್ರಯಾ ಪಣ್ಯಃ ಯಸ್ತು ನಿಕಷೋಪಿ ವಿದುಷಾಂ ಕೃಷ್ಣಗುಣೋಲ್ಲಾಸನಃ ಪೃಥುಸ್ಕಂಧಃ ತಮಿಮಂ ಸಹೃದಯಮುದಯೇ ಭಾಗವತಂ ಗ್ರಂಥರತ್ನಮಿವ ವಂದೇ. ನಿಗಮನಂ ಸಾಶೀತಿ ಶತಸಂಸ್ಥಾನ ವಿಮರ್ಶಾತೆ ಅಸ್ತಿ ವಾರ್ತಿಕಂ ಸಹಸ್ರನಾಮ ಪಾಠಾನುಬಂಧಾನ ಲಘು ಶೋಧಕಂ ಆಗಮಂ ಮಂತ್ರಸಿದ್ಧಾಂತಂ ಜಾನಾನಾಃ ಸಜ್ಜನಾಃ ಇಹ ಸಹಸ್ರನಾಮ ಭಾಷ್ಯಾಣಾಂ ವಾರ್ತಿಕಂ ಜಾನತೆ ಅಂಜಸಾ ರಾಮಾಖ್ಯ ಸಜ್ಜನ ಮನಃ ಪ್ರತಿವಿಷ್ಟ ಶಕ್ತೇ ವಿಷ್ಣೋರಯಂಕಿಲ ಕೃತಃ ಪರಿಚೋದನಾಯಾಃ ನಾಮ್ನಾಂ ಸಹಸ್ರಮಿಹ ಸತ್ಪಠಿತ ಪ್ರಕಾರಂ ನಿರ್ವಿಷ್ಟಮೇವಮಿತಿ ವಾರ್ತಿಕ ಸತ್ಪ್ರಬಂಧಃ ದೃಷ್ಟ್ವೇಮಾಂ ಲಿಖ್ಯಮಾನಾಂ ಕೃತಿಮಪಿ ಚ ಮಯಾ ಬಾಲಭಾವೇನ ಚೇತ್ತಂ ಚಿತ್ರಸ್ಥಾ ಸಾಪಿ ಲಕ್ಷ್ಮೀಃ ಸ್ಮಿತಮಿಹ ತನುತೆ ವಿಷ್ಣುದಕ್ಷಾಂಕ ಸಂಸ್ಥಾ ನ ಅಕಸ್ಮಾದೇತದಿಷ್ಟಂ ತದಿಹ ವಿಭುಗುಣಪ್ರೀತಿ ದತ್ತಾಯತಾಕ್ಷಿ ಲಕ್ಷ್ಮೀಃ ಶ್ರೀವೈಷ್ಣವಾನಾಂ ಸದಸಿ ಶಿಶುಮಿಮಂ ಕ್ರೀಡಯತ್ಯೇವ ಮನ್ಯೇ ಇತಿ ವಿಜ್ಞಾಪಕಃ ಶ್ರೀರಾಮಶರ್ಮ.